श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। गुरुवायुपुरीश मणिमङ्गलस्तवः कविताजितकल्लोलि कन्यकाकान्तवक्षसे करुणादिगुणाढ्याय कमलानिधये नमः। गुरुवायुपुरीवास कुरुक्षेत्रीय सारते गुरुचित्तकृतावास कुरु किञ्चित् कृपामयि। गुरुरुत गुरुवायुराञ्जनेयः गुणकथने गुरुवायुभोजनो वा। गुरुरय महिमण्डलस्य नालं तव गुरुवायुपुरादिनाथ कोऽहं। गुरु सदागति पत्तननायकं कुरु सदा ह्यदि सद्गतिदायिनं। मरुभुवीव भवे भगवान् भूत उरुसुदेव सतां तपसा ह्ययं। वाचस्पति सन् सततं गृहस्थः सदा गतिं चैति तमेनमाप्य। वाचस्पतिं चापि सदा गतिं यः स्वपत्तनाख्यागतमातनोति। तापजाल पापजाल शापजालपीडितः जीवराशिरत्ननाम जीवनं यदीच्छति। जीववायुपत्तनेन्द्रपादसेवनं विना तस्य कानुभूतलेऽत्र विद्यते गतिः परा। गुर्वग्रिमित्रपरिपूजनहीनमेनं मां पापिनं निरयागमिनमत्र पातुं। गुर्वग्रिमित्रपुरनाथ विना भवन्तं नालं परः शरणमस्ति ततो गतस्त्वां। जीवसमीरणनगरवरान्तः जीवनमेकं जगतां जयति। जीव तदेतत् ह्यदि कुरुषे चेत् जीवनमत्र परत्र च ते स्यात्। आनीते गुरुणा पुरात्र मरुता शेषाचले श्रीनिधिः सर्वेषां सकले स्फीतानि वितरन् जागर्ति काले कलौ। अस्मिन् श्रीगुरुणा पुरोत मरुता सम्पूजितः श्रीनिधिः सर्वेषां सुलभस्ततोऽपि सकलं स्वाञ्छितं वर्षति। हनुमतिप्रीतिमुपागतः सन् द्वेधापरः स्वाकृतिमाददानः गुरुवाञ्छनादौ गुरुवायुपुर्याम् इत्यस्ति सर्वान् परिपालयन्नः। दिशनसमीरणपत्तननायक तावकशोभनपादपयोजं मनसि मनागिव कलयितुमीहे। तत्कुरु तत्कुरु तदलं करुणाकरता तव किल महिता मय्यपि पापिनि विततिं गमिता। करुणाकरसुतमुखसरणेर्माम् इति किल कविता विहतिं तनुषे। मणिपाटुकया मधुरं भगवन् संयोज्य त्वं पादसरोजं मम किल हृदये विहतिं तनुषे मन्ये धन्यं मम चात्मनं। मणिपाटुकया मम कन्यकया मधुरं कञ्चन संयोज्य वरं मम कुरु नन्दतुनर्तनरङ्गं मानसमुञ्जलोचनशीघ्रं। गोदामस्या सहजां पूर्वां दयया ह्येवं भगवन्न करोः। प्रार्थनया किं रक्षितुमिच्छन् वर्णानेवं वाचयसि त्वाम्। उद्भवनयने नन्दुतवाब्बाष्पं जनयति यत्ते सुन्दरवर्ष्म। तन्मम नयनद्वन्द्वं नु कन्दा द्रक्ष्यति भगवन् तद्वत् किञ्चित्। भगवन् भवतो मङ्गलमङ्गल विग्रहसेवा कुतुकी पूर्वम्। आगामहो मध्ये मार्गं केन निवृत्तस्तं न हि जाने। घटयसि वाञ्छितमस्य हि तत्तत् दर्शनमेकं वितरसि न त्वं। तदपि च दास्यसि वितरणविद्वन् प्रभुरिहरोद्धुं प्रकृतिं को वा। प्रतिकृतिरनया भगवन् भवतः दत्ता मधुरा भक्तजनेन। किञ्चिदिवाहं चेतो नयने तत्र निधाय प्राप्तसुखोऽस्मि। नालस्य मूलं चरणाङ्गुलिभ्यां पद्मं प्रसूनं परपङ्कजेन। गृह्णन् गृहीतं हृदयाम्बुजं नो मदीयमावेदयसीति मन्ये। युक्तं तदेतत् हृदयाम्बुजे त्वां नालं विधातुं विषेकलोलः सोऽहं ततस्त्वं स्वयमेव गृह्णन् अनुग्रहं कञ्चन सन्तनोषि। त्वया गृहीतेऽपि हृदम्बुजाते कुर्वन्ति लीला विषया कुतोऽत्र। आधारहीना अपि नाम ते स्युः त्वत्सृष्टदेशे महिमास्ति कापि। गुरुवायुपुरीनाथस्तुतिः श्रीनिधिना कृता गुरुणा भक्तिभारेण पठतां भवतु श्रियै। इति गुरुवायुपुरीश मणिमङ्गलस्तवः समाप्तम्।